वक्रतुण्ड वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम नमो गुरुभ्यो नमः। सर्वेभ्यः नमः। नमः सर्वेभ्यः। नमो नमः। अद्य निजन्ताः प्रेरणार्थकाः इति विषये पठामः। एकनिमिषं। स्क्रीन् दृश्यते वा? न दृश्यते। एकनिमिषम्। इदानीं दृश्यते वा? आम्। अस्तु। आदौ केचनानि उदाहरणानि पश्यामः। लेखकः कथां लिखति। प्रकाशकः लेखकेन कथां लेखयति। अत्र लिखति इति अस्ति, लेखयति इति अस्ति। अर्थः कः? लेखकः कोऽपि वक्तुं? लिखति इति पदस्य अर्थः लेखः एव लिखति। अनन्तरवाक्ये लेखयति इति चेत् लेखकेन कथां लिखति। प्रकाशकः लेखकः प्रकाशकं लेखितुं प्रेरयति। लिखति इत्युक्ते अत्र लेखकः स्वयमेव कार्यं करोति, लेखनस्य कार्यं करोति। अत्र लेखयति इत्युक्ते कथां लेखकः स्वयमेव न लिखति, प्रकाशकः तं प्रेरयति, लिखतु, कथां लिखतु इति प्रेरयति। अतः अत्र लिखति इति अस्ति, लेखयति। लता हसति। स्वयमेव किमपि चित्रं दृष्ट्वा लता हसति। विदूषकः लतां हासयति। विदूषकः किमपि हास्यप्रसङ्गं वदति, तं श्रुत्वा लता हसति। स्वयमेव न हसति, किमपि श्रुत्वा हसति। अश्वः धावति। स्वयमेव अश्वः धावति। सैनिकः अश्वं धावयति। इत्युक्ते अश्वः स्वयमेव न धावति, सैनिकः धावनार्थम् अश्वं प्रेरयति, धावतु इति प्रेरयति। सः लिखति, हसति, धावति, ये सर्वे अनिजन्तानि रूपाणि। अत्र निजन्तमेव नास्ति। लेखयति, हासयति, धावयति। अत्र अय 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 इति श्रूयते किल, तदेव निजन्तरूपम्। प्रेरणार्थकानि क्रियापदानि निजन्तानि इति उच्यन्ते। स्पष्टं वा एतावता? किमपि संशयः अस्ति वा? अतः निजन्तरूपं कथं सिद्ध्यति? किमपि प्रत्ययः योजयित्वा एव सिद्ध्यति। अतः तस्मात् पूर्वं प्रत्ययस्य विषये अहं किञ्चित् वदामि, तदनन्तरं निच् प्रत्ययः इत्युक्ते किम् इति पश्यामः। सप्तविधाः प्रत्ययाः सन्ति।
सनादिः विकरणं तिङ् कृत् सुप् स्त्री तद्धितः इति। अत्र वयं सर्वे जानीमः सुप् प्रत्ययः योजयित्वा सुबन्तं भवति, तिङ् प्रत्ययः योजयित्वा तिङन्तं भवति। प्रत्ययः द्वयमपि पदमेव सिद्ध्यति, किन्तु क्षम्यतां महोदय, बृहत् कर्तुं शक्नोति वा? किम्? स्क्रीन् बृहत् कर्तुं शक्नोति वा? बृहत् वा? मम दृष्टिः बृहत् no let me see whether I can't do it. It's astu mahoday, I will figure out. अस्तु। अन्ये सर्वे द्रष्टुं शक्नुवन्ति वा? किमपि क्लेशः अस्ति वा? आम् शक्नोति। ओके, धन्यवादः। तत्र सप्तविधाः प्रत्ययाः सन्ति। तत्र तद्धितप्रत्ययः, स्त्रीप्रत्ययः, ये द्वयमपि प्रातिपदिकं सिद्ध्यति। कृत् प्रत्ययः अपि अस्ति। त्रयः प्रत्ययाः सन्ति। तद्धितप्रत्ययः, स्त्रीप्रत्ययः, कृत् प्रत्ययः योजयित्वा प्रातिपदिकं सिद्ध्यति। विकरणं तिङ् प्रत्ययः योजयित्वा तिङन्तं सिद्ध्यति। अत्र विकरणमेव कार्यं न करोति। तिङ् प्रत्ययः, विकरणप्रत्ययः द्वयमपि योजयित्वा एव तिङन्तं सिद्ध्यति। उदाहरणार्थं पठति, पट् इति धातुः अ अस्ति, ति अस्ति। अत्र अविकरणप्रत्ययः, ति इति तिङ् प्रत्ययः। सनादिप्रत्ययः, सनादिप्रत्ययः 12 प्रत्ययाः सन्ति। केचन प्रत्ययाः योजयित्वा प्रातिपदिकं सिद्ध्यति, केचन प्रत्ययाः योजयित्वा धातुः सिद्ध्यति। अत्र निच् प्रत्ययः सनादिप्रत्ययः, सः प्रत्ययः योजयित्वा नूतन धातुः सिद्ध्यति। अतः निच् प्रत्ययः योजयित्वा धातुः सिद्ध्यति। यथा तद्धितप्रत्ययः योजयित्वा प्रातिपदिकं सिद्ध्यति, तथा निच् प्रत्ययः योजयित्वा धातुः सिद्ध्यति। निच् प्रत्ययः इत्युक्ते किम्? अत्र निच् नकारः अस्ति, ई अस्ति, चकारः अस्ति। नकारः चकारस्य लोपः भवति, अतः केवलम् ई अवशिष्यते। निच् प्रत्ययः इत्युक्ते ई एव निच् प्रत्ययः। तत् योजयित्वा एव नूतन धातुः सिद्ध्यति। फार्मुला अस्ति अत्र। धातुः योगः निच् प्रत्ययः निजन्त धातुः भवति। निजन्त धातुः इत्युक्ते नूतन धातुः। अत्र धातुपाठे नास्ति। धातुपाठे केवलं धातुः अस्ति। पट्, काद् इति धातुः अस्ति। निजन्त धातुः पाटी, कादि ये सर्वे नास्ति। अतः निजन्त धातुः नूतन धातुः निच् प्रत्ययः योजयित्वा भवति। उदाहरणं पश्यामः। अत्र धातुः पट् अस्ति, निच् प्रत्ययः ई अस्ति। द्वयमपि अत्र पट् इप् आ ट, तदनन्तरं निच् प्रत्ययः ई अस्ति। अत्र अकारः आकारः इति वृद्धिः भवति। अत्र कार्यम् एकं कार्यं भवति। निजन्त धातौ एकं कार्यं भवति। किं कार्यं? वृद्धिकार्यं। कस्य वर्णस्य वृद्धिकार्यम्? उपधावर्णस्य वृद्धिकार्यम्। उपधावर्णः इत्युक्ते किम्? उपधावर्णः अकारः एव उपधावर्णः। अत्र टट्, तत्र ट अन्तिमवर्णः, तस्मात् पूर्वम् अकारः अस्ति। अतः अकारः उपधावर्णः। यः वर्णः अन्तिमवर्णात् पूर्वम् अस्ति, सः वर्णः उपधावर्णः। अन्तिमवर्णः टकारः अस्ति, तस्मात् पूर्वं
किम् अस्ति? उपधावर्णः अकारः अस्ति, तस्य वृद्धिः भवति। केवलम् अकारस्य वृद्धिः एव भवति, अन्ये किमपि वर्णानां वृद्धिः न भवति। केवलम् उपधावर्णः अकारः अस्ति चेत् तस्य वृद्धिः भवति आकारः इति। तदनन्तरं इ प्रत्ययः, अतः पाटी, पट् पाट् इति भवति। निच् प्रत्ययः इ अस्ति, अतः पाटी नूतन धातुः। धातुपाठे पट् धातुः अस्ति, पाटी इति नूतन धातुः निच् प्रत्ययः योजयित्वा सिद्ध्यति। अत्र किमर्थं वृद्धिकार्यं भवति? तस्य आवश्यकता किम् इत्युक्ते सूत्रमस्ति, नियमः अस्ति। यदा निच् प्रत्ययः इ अस्ति तस्मात् पूर्वम् उपधावर्णः अकारः अस्ति चेत् वृद्धिः भवति इति। अतः अत्र वृद्धिकार्यं भवति। यत्र शब्दस्य अन्ते निच् प्रत्ययः इ श्रूयते सः निजन्तः, अतः पाटी इति निजन्त धातुः, निजन्त रूपम्। सर्वदा वृद्धिः भवति वा उपधावर्णस्य अकारस्य? न। अत्र गम् नम् ब्रम् रम् एते धातवः अन्ते किम् अस्ति? मकारः अस्ति। अत्र धातौ अन्ते मकारः अस्ति चेत् तेषां वृद्धिः न भवति। अतः घमि नमि भ्रमि रमि इत्येव, गामि नामि इति न भवति। अन्येषु सर्वेषु धातुषु भवति। उपधावर्णः अकारः अस्ति चेत् केवलं 4 धातवः सन्ति, तेषु सर्वेषु अकारस्य उपधावर्णः अकारस्य वृद्धिः न भवति। स्पष्टं वा? किमपि संशयः अस्ति वा? स्पष्टं। धन्यवादः। प्रथमः वाक्यं, प्रथमं वाक्यम्, अयं प्रत्ययः सर्वेभ्यः धातुभ्यः विधीयते, तस्य अर्थं? सर्वेषु धातुषु, सर्वेषु धातुषु इत्युक्ते धातुपाठे अत्र 2000 धातवः सन्ति किल, तेषु सर्वेषु निच् प्रत्ययः योजयित्वा निजन्तरूपं सिद्ध्यति। न विधीयते इत्युक्ते सर्वेभ्यः धातुभ्यः विधीयते इत्युक्ते योजयते वा? इट् हैपेन्स्। अयं प्रत्ययः सर्वेभ्यः धातुभ्यः विधीयते मीन्स् it happens in all the dhatus. अस्तु अस्तु, for all the dhatus, sarvebhyah dhatubhyah, for all the dhatus it happens. अस्तु, धन्यवादः। निच् प्रत्ययस्य योगेन नूतनस्य धातोः निर्माणं भवति। ईदृश धातवः आतिदेशिकाः धातवः इति उच्यन्ते। अत्र धातुपाठे ये धातवः सन्ति ते सर्वे औपदेशिकधातवः, किन्तु नूतनधातुः निजन्तधातवः ते सर्वे अपि आतिदेशिकधातवः। वयमेव तस्य निर्माणं कुर्मः, अत्र धातुपाठे नास्ति, अतः आतिदेशिकधातवः इति उच्यन्ते। पट् पाटी इति भवति, तादृशं हस् हासि, चल् चालि, दह् दाहि, एतेषु सर्वेषु धातौ पश्यन्तु उपधावर्णः अकारः अस्ति, अतः एव वृद्धिः भवति। पट् इत्यस्य लट्लकाररूपं पठति, पाटी इत्यस्य लट्लकाररूपं पाठयति, तादृशं हसति हासयति। अत्र सर्वत्र प्रथमवर्णः अ, प, पा, ह, हा, च, चा, द, दा, तदनन्तरं ति पूर्वं यकारं योजयतु, निजन्तरूपं सिद्ध्यति।
एतादृशं स्मरन्तु। प्रथमवर्णः वृद्धिः भवति, तदनन्तरं ति पूर्वं यकारः योजयतु। अतः पठति पाठयति, हसति हासयति, चलति चालयति, एतादृशं भवति। महोदय, एकः प्रश्नः। इकारादेशः तत्र is that for both set and anit datavah? इकारः आमाम्. Oh, okay. So it's different. It's not that it, that idagama nasti. No, not that idagama. This is pratyaya. I pratyaya. Okay. इडागमः नास्ति. यद्यपि प्रत्यय नास्ति वा? किं? That idagama, like set anit, that idagama pratyaya. That is different. That is different. अत्र सर्वत्र अय इति श्रूयते। किमर्थम् अय इति भवति इत्युक्ते अत्र ई स्थाने निजन्तप्रत्ययः निच् प्रत्ययः ई स्थाने अय आदेशः भवति। अत्र केचनानि सोपानानि सन्ति। इदानीं तस्मिन् विषये न चर्चां कुर्मः, केवलं जानन्तु अत्र निच् प्रत्ययः ई स्थाने अय आदेशः भवति। अतः एव सर्वत्र अय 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 इति श्रूयते। तदनन्तरं तिङ् प्रत्ययः ति योजनीयम्। स्पष्टं वा? This aya is different from the churadigana, like a chorayati aya. तत्रापि तादृशम् एव, किञ्चित् अत्र किञ्चित् भेदः अस्ति। तस्मिन् विषये अपि अहं वक्ष्यामि किञ्चित् समयानन्तरम्। इदानीं पाठि अत्र ई स्थाने अय आदेशः भवति, तदनन्तरं तिङ् प्रत्ययः योजयित्वा पाठयति इति सिद्ध्यति। अत्र पाठि धातुः, अत्र पाठ, तदनन्तरम् ई, तिङ् प्रत्ययः ति। पाठ अनन्तरम् ई स्थाने अय आदेशः भवति, तिङ् प्रत्ययः ति, अतः पाठयति। पाठि तस्य लट्लकाररूपं पाठयति। धातुपाठे 200 धातवः सन्ति। प्रत्येकस्मात् धातोः निच् प्रत्ययः कृते 200 नूतनाः धातवः सिद्धयन्ति। यथा धातुपाठे 200 धातवः सन्ति, तादृशं नूतनधातवः 200 वयं निर्माणं कर्तुं शक्नुमः। स्पष्टं वा? किमपि संशयः अस्ति वा? निच् प्रत्ययः इत्युक्ते किं? तस्य अर्थः किं? निच् प्रत्ययः अर्थद्वये भवति। स्वार्थे निच्, प्रेरणार्थे निच्। कोविदा परीक्षा दृष्ट्या केवलं प्रेरणार्थे निच् एव आवश्यकं, किन्तु स्वार्थे निच् विषये अपि किञ्चित् जानन्तु। स्वार्थे निच्, दशमगणस्य धातवः सर्वे अपि स्वार्थे निच्। चुरादिगण धातवः, दशमगण इत्युक्ते चुरादिगण। दशगणाः सन्ति किल, स्वादिगण, अदादि, जुहोत्यादि इत्यादयः। तत्र दशमगणः चुरादिगणः, तस्य धातवः सर्वे अपि स्वार्थे निच्। तस्य रूपाणि कथं भवति? स्वार्थे निच् इत्युक्ते स्वार्थे, अत्र प्रेरणार्थे न। एतावता वयं किं पठितवन्तः? अत्र अयति इति श्रूयते चेत् प्रेरणार्थः इति, किन्तु दशमगणे, केवलं दशमगणे अत्र रूपाणि कथं भवति? चोरयति, चिन्तयति, गणयति, क्षालयति, मार्जयति, ते सर्वे अपि स्वार्थे निच्, स्वार्थे। उदाहरणं पश्यामः। तत्रापि
चुर् धातुः भवति, चोरयति इत्यस्य धातुः चुर्, स्वार्थे निच् योजयित्वा चोरि इति भवति। स्वार्थे निच् इत्युक्ते इ प्रत्ययः एव, तादृशं चिन्त्, तत्र इ प्रत्ययः योजयित्वा चिन्ति इति भवति। उदाहरणं दृष्ट्वा स्पष्टं भवति। अम्बा चित्रं मार्जयति इत्युक्ते अम्बा स्वयमेव चित्रं मार्जयति इति अर्थः। अम्बा सेवकेन चित्रं मार्जयति इत्युक्ते अम्बा स्वयमेव न कार्यं करोति, स्वयमेव न मार्जयति, किन्तु सेवकं प्रेरयति मार्जयतु इति। प्रथमवाक्यं स्वार्थे निच्, द्वितीयवाक्यं प्रेरणार्थे निच्। अवगच्छन्ति वा? The dhatu are the same for Yes. both. Yes. So रूपं समानं भवति। स्वार्थे निच् वा प्रेरणार्थे निच् वा रूपं समानं भवति, किन्तु अर्थे भेदः अस्ति। वयं वाक्यं दृष्ट्वा वक्तुं शक्नुमः अत्र स्वार्थे निच् अस्ति वा नो चेत् प्रेरणार्थे निच् अस्ति वा इति वाक्यं दृष्ट्वा वयम् अवगन्तुं शक्नुमः। अत्र अवगच्छन्ति किल? अम्बा चित्रं मार्जयति इत्युक्ते किम्? अम्बा एव चित्रस्य मार्जनं करोति। किन्तु द्वितीयवाक्ये किं भवति? अम्बा सेवकेन चित्रं मार्जयति इत्युक्ते अम्बा न मार्जनं करोति, सा सेवकं प्रेरयति, मार्जनार्थं प्रेरयति। अतः द्वितीयवाक्यं प्रेरणार्थे भवति, प्रथमवाक्यं स्वार्थे भवति। स्पष्टं वा? किमपि प्रश्नः अस्ति वा? So स्पष्टं महोदय, परन्तु धातवः दशमगणधातूनां विषये निच्, स्वार्थे निच् and nijantarte niche are the same. So you're not generating 2,000 additional dhatavaha. Yeah, that is right. Yes, yes, that is correct. So अत्र द्वयमपि निच् प्रत्ययः एव योजनीयम्, अतः नूतनधातुः इति न। सत्यम्। अर्थस्य विषये एव नूतनम्। आम् आम्, रूपं समानम्, अर्थे एव भेदः अस्ति। सो तर्हि किमर्थं निच् प्रत्ययः योजनीयः इत्युक्ते भाषायां दृश्यते, अतः एव भाषायाम् एतादृशम् अस्ति, अतः स्वार्थे निच् प्रेरणार्थे निच् इति रूपं समानं भवति चेदपि अर्थे भेदः अस्ति इति कारणेन वयं निच् प्रत्ययः अत्र योजितवन्तः। स्पष्टं वा? स्पष्टं महोदय। अस्तु, अत्र प्रेरणार्थे निच् वयं पूर्वमेव दृष्टवन्तः। अत्र प्रथमगणतः नवमगणपर्यन्तं ये धातवः सन्ति ते सर्वे अपि प्रेरणार्थे भवति। स्वार्थे निच् इत्युक्ते केवलं दशमगणस्य धातवः। प्रेरणार्थे इत्युक्ते सर्वेषु गणेषु भवति, प्रथमगणे अपि भवति, द्वितीयगणे अपि भवति, दशमगणे अपि भवति प्रेरणार्थे निच्। ओके, किन्तु अत्र स्वार्थे प्रेरणार्थे भेदः कः इत्यस्य कारणेन अहं केवलं वदामि प्रथमगणतः नवमगणपर्यन्तम् इति। ओके, सो प्रेरणार्थे सर्वेषु गणेषु भवति, दशमगणे अपि भवति, प्रथमगणे अपि भवति, सर्वेषु गणेषु प्रेरणार्थे निच् भवति एव। स्वार्थे निच् केवलं दशमगणे भवति। अत्र वयं दृष्टवन्तः पठति पाठयति। पठति इत्युक्ते स्वयमेव पुत्रः पाठं पठति इति अर्थः। अम्बा पुत्रं पाठं पाठयति इत्युक्ते स्वयमेव पुत्रः पाठं न पठति, अम्बा तं प्रेरयति, पठनार्थं प्रेरयति, परीक्षा आगमिष्यति पठतु इति पुत्रं प्रेरयति, अतः पुत्रः पठति। अस्तु, तो दशमगणे अपि प्रेरणार्थे निच् भवति एव, किन्तु रूपं समानं भवति। स्वार्थे निच् वा प्रेरणार्थे निच् वा
रूपं समानमेव भवति, किन्तु भेदः वाक्यं दृष्ट्वा एव वयं वक्तुं शक्नुमः। प्रथमवाक्यं किं भवति? आपणिकः फलानि तोलयति इत्युक्ते आपणिकः स्वयमेव तोलनस्य कार्यं करोति, कोऽपि तं न प्रेरयति तोलयतु इति, स्वयमेव सः करोति। किन्तु द्वितीयवाक्ये आपणिकः सेवकेन फलानि तोलयति, आपणिकः सेवकं प्रेरयति, तोलनार्थं प्रेरयति। सर्वदा तृतीय विभक्त्या रूपं सुबन्तस्य एव प्रयोजनं कुर्मः। तस्मिन् विषये अग्रिमवर्गे अहं पाठयिष्यामि। सत्यम्। अस्तु। अतः स्वार्थे निच् तोलयति तत्रापि अस्ति, प्रेरणार्थे निच् अपि अस्ति। वाक्यं दृष्ट्वा एव वयं वक्तुं शक्नुमः कुत्र स्वार्थे कुत्र प्रेरणार्थे अस्ति इति। अतः दशमगणे स्वार्थे वा प्रेरणार्थे वा रूपं समानं भवति, किन्तु अर्थे एव भेदः अस्ति। अस्तु। दशमगणस्य धातोः नित्यम् एकः एव निच् प्रत्ययः भवति। अत्र स्वार्थे उदाहरणार्थं पट् धातु स्वीकुर्मः। अत्र पठति, पाठयति। अत्र पठति तत्र किमपि निच् प्रत्ययः नास्ति, किन्तु पाठयति अत्र भवति। दशमगणे किं भवति? अत्र स्वार्थे निच्, चोरयति निच् अस्ति अत्र, किन्तु प्रेरणार्थं पुनः एकवारं निच् प्रत्ययः न योजनीयं। सर्वदा एकमेव निच् प्रत्ययः भवति, अत्र कैन्सलेशन् भवति। अतः सर्वदा एकः एव निच् प्रत्ययः अवशिष्यति। ओके, अतः स्वार्थे निच् इत्युक्ते एकः निच् प्रत्ययः योजनीयं, प्रेरणार्थे इत्युक्ते निच् प्रत्ययः द्वयं योजनीयम् इति न, सर्वदा एकः एव निच् प्रत्ययः भवति। अतः दशमगणस्य धातोः नित्यम् एकः एव निच् प्रत्ययः भवति। सः आवश्यकं चेत् स्वार्थे भवति, नो चेत् प्रेरणार्थे भवति, प्रयोक्तव्यः। इदानीं निजन्तरूपाणि पश्यामः। अत्र अकारः आकारः इति भवति, तदनन्तरं ति पूर्वं यकारः योजनीयम्। अत्र पठति इति अस्ति चेत् निजन्तरूपं किं भवति? पाठयति। पाठयति। पकारः पा इति भवति, तदनन्तरं यकारः ति पूर्वं योजनीयम्। अत्र लट्लकारे अनिजन्तरूपे पकारः पाकारः इति निजन्ते भवति, तदनन्तरं ति पूर्वं यकारः योजनीयम्। सो पठति परीक्षायाम् अनिजन्त लट्लकाररूपम् एव दास्यति। अतः कथं वयं ज्ञातुं शक्नुमः चेत्, पठति इति लट्लकाररूपं दीयते चेत् पकारः पाकारः इति भवति, ति पूर्वं यकारः योजनीयम्। हसति सर्वाणि धातुरूपाणि निजन्ते will end as इकारान्तरूपाणि एव। निजन्तधातुः सर्वे अपि इ एव श्रूयते। पाटी, हासि, खादि एतादृशम्। हसति, हासयति। नयति, नयति, नायति, नाययति। नकारः ना इति भवति, यकाराति पूर्वं यकारः योजनीयम्। अतः नयति, नाययति। क्षम्यतां महोदय, नि इस् न अधिकम् इ।
means न, nakara तत्र adhikam e. तत्र तत्र इदानीं न गच्छन्तु, तत्र इदानीं न गच्छन्तु। केवलं परीक्षा दृष्ट्या वदामि। अत्र परीक्षासमये समयः न भवति, झटिति करणीयम्। अत्र पठति इत्युक्ते किम्, नयति इत्युक्ते किम्, अतः नयति शार्ट्कट् मेथड्, तस्मिन् विषये अहं वक्ष्यामि। किन्तु पूर्वम् आदौ वयं रूपाणि विषये किञ्चित् अवगच्छामः, तदनन्तरं कथं भवति, कथं नी इति धातुः कथं नाययति इति भवति इति विषये अन्यस्मिन् समये वयं द्रक्ष्यामः। इदानीं केवलं एतत् फार्मुला अप्लै कृत्वा वदन्तु। स्मरति, स्मारयति, सम्यक्, स्मारयति। तरति, तारयति, तारयति। धरति, धारयति। सम्यक्। सर्वे अपि प्रयत्नं कुर्वन्तु। संहरति, तत्र सम् इति उपसर्गः, तदनन्तरं हा इति भवति, ति पूर्वं यकारः योजनीयं। संहरति, संहारयति। त्यजति, अत्र अकारः या इति भवति। पूर्वम् इत् अस्ति, किन्तु त्य अत्र यकारः आ इति भवति। त्याजयति। भवति, भावयति, सम्यक्। नश्यति, अत्र नाशयति। अत्र सर्वेषु धातौ पश्यन्तु, क्रियापदानि तत्र पश्यन्तु। अत्र ट स द्वितीयवर्णः र एतादृशम् अकारः श्रूयते, किन्तु अत्र इष् इति अस्ति द्वितीयवर्णः, अतः नाशयति इति न भवति, नाशयति। स्मरन्तु, नश्यति, दोषः भवति सर्वदा, ओ नश्यति वा, तस्य रूपं नाशयति इति भवति इति न, नाशयति, नश्यति, नाशयति। सो अकारः द्विवारम् आदेशः इति वा? ओ आय आय आय, ओके, इष् प्लस् आय, अस्तु अस्तु। नश् धातुः अयति योजयित्वा नाशयति। अस्तु अस्तु। एतेषु धातुषु वृद्धिः न भवति, किञ्चित् रूपं भिन्नः भवति। गम्, गच्छति इत्युक्ते गमयति। एतेषु धातुषु अत्र किं करणीयम् इत्युक्ते धातुः स्वीकुर्वन्तु, तदनन्तरम् अयति योजयतु। ई स्थाने अय आदेशः भवति, तिङ् प्रत्ययः ति, अतः गम् धातुः योगः अयति, गमयति। नम् धातुः तस्य रूपं किं भवति? नमयति। अत्र नम् धातुः योगः अयति, नमयति। नो चेत् अत्र केवलं ति पूर्वं यकारः योजनीयं, वृद्धिः न भवति। नकारः नाकारः इति न भवति। गच्छति एव किञ्चित् भिन्नः भवति, गच्छति, गमयति। अतः धातु स्वीकृत्य करणीयं, गम् योगः अयति इति। सो नमति, नमयति। ओ क्षम्यतां, भ्रमति, भ्रमयति। अत्र केषुचित् पुस्तकेषु भ्रामयति इति अस्ति, दोषः। भ्रमयति एव, भ्रामयति न। भ्रमति, भ्रमयति। रमते, रमयते, रमयति। अत्र परस्मैपदरूपं वा नो चेत् आत्मनेपदरूपं वा
सर्वदा अत्र अयति एव अन्ते श्रूयते. अतः रमयति. रम धातुः योगः अयति रमयति. So vibhakti, not vibhakti, but like prathama purusha tinganta pratyayani pratyayaha tinga parasmai pada roopam iva upayujyate. आम् आम् वस्तुतः उभयपदिनः तस्मिन् विषये अपि अहं वक्ष्यामि. ओके. अतः ति पूर्वं यकारः योजनीयम्. अत्र सर्वत्र गच्छति त्यजतु. नमति तस्मात् पूर्वं ति पूर्वं यकारः. भ्रमति तस्मात् पूर्वं यकारः. रमते ते अत्र ति एव भवति. रमयति यकारः योजनीयं. ते पूर्वं यकारः योजनीयं. रमयति. तदनन्तरं केषु धातुः अस्ति तत्रापि वृद्धिः न भवति, किन्तु तत्र विषयः एव किञ्चित् भिन्नः भवति. अत्र वन्द् धातुः तत्र उपधावर्णः अकारः एव नास्ति. अत्र दकारः अस्ति, नकारः, तस्मात् पूर्वमेव अकारः अस्ति. अत्र उपधावर्णः अकारः नास्ति. अतः तत्रापि वृद्धिः न भवति एव. वन्दते वन्दयति. वन्देयति और वन्दयति. वन्दयति. ओके. सो सिंपल फॉर्मुला. अत्र धातु स्वीकुर्वन्तु. अयति योजयतु. वन्द् योगः अयति वन्दयति. अत्र किं भवति? कंपयति. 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 कंप योगः अयति कंपयति. लम्ब लम्बयति. स्पष्टं वा? किमपि प्रश्नः अस्ति वा? अस्तु. अत्र आदौ वयं किं दृष्टवन्तः? अकारः अस्ति चेत् आकारः इति वृद्धिः भवति, किन्तु इकारः ऊकारः ऋकारः अस्ति चेत् तेषां गुणः भवति. उदाहरणं पश्यामः. तदनन्तरं ति योजनीयम्. उदाहरणं दृष्ट्वा स्पष्टं भवति. अतः ई स्थाने एकारः. अत्र आनिजन्तरूपं लिखति इति अस्ति. लि ले इति भवति. ई स्थाने ये. अतः लिखति लेखयति. लि स्थाने अत्र ई अस्ति किल. इल् योगः ई. सो लि ले इति भवति. प्रथमवर्णः एव द्रष्टव्यम्. ओके. लि स्थाने ले. तदनन्तरं ति पूर्वं यकारं योजयतु. लिखति लेखयति. क्षिपति क्षेपयति. सम्यक्. क्षेपयति. प्रविशति प्रवेशयति. प्रवेशयति. अत्र उपसर्गः प्र अस्ति. वि वे इति भवति. प्रवेशयति. उपदिशति उपदेशयति. उपदेशयति. नो नो उपदेश दे इति भवति किल. अत्र प्रविशति. उपदेशयति. उपसर्गः विषये चिन्ता मास्तु. अत्र केवलं क्रियापदं किम्. अत्र वि अस्ति चेत् वे इति भवति. दि अस्ति चेत् दे इति भवति. तदनन्तरम् उपसर्गः योजनीयम्. अतः उपदेशयति. खिद्यते. खेद्यते. खेद्यति. खेदयति. खेदयति. अत्रापि आम्. यथा नश्यति नाशयति इति भवति तादृशं खिद्यते खेदयति इति भवति. ओके. यथा नश्यति नाशयति तादृशं खिद्यते खेदयते. स्मरन्तु, किञ्चित् रूपं भिन्नः भवति. तादृशम् ऊ स्थाने वो. अत्र कुप्यति.
कु स्थाने को भवति कोपयति कोपयति अतः कु स्थाने को भवति ति पूर्वं य योजयतु को कुप्यति कोपयति तुष्यति तोषयति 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 क्रुध्यति क्रोधयति क्रोधयति क्रोधय बुध्यते बोधयति नुदति नोदयति सम्यक् नोदयति तादृशं ऋ स्थाने अर् एकनिमिषम् कृषति ऋ अस्ति इक् ऋ स्थाने अर् भवति अतः कर्षयति कर् इति भवति ते पूर्वं यकारः योजनीयम् अतः कर्षयति नृत्यति किं भवति नर्तयति सम्यक् स्पृशति स्पर्शयति एतादृशं सो परीक्षा समये केवलम् अन्यजन्त लट् रूपं दीयते चेत् किं कुर्वन्ति एतादृशं कुर्वन्ति चेत् सरलः भवति सो अन्ये स्वराः अस्ति किल अत्र आ इ उ धावति अत्र किमपि परिवर्तनं न भवति केवलं ति पूर्वं यकारः योजनीयम् अतः धावति किं भवति धावयति धावयति खादति खादयति क्रीडति क्रीडयति सम्यक् कूजति आरोहति आरोहयति सम्यक् किन्तु अत्र एकमपि विषयमस्ति इदानीं न अस्तु स्पष्टं वा एतावता किमपि प्रश्नः अस्ति वा महोदय यत्र यकारः अस्ति खिद्यते बुध्यते ते सर्वे दशमगणे अस्ति वा खिद्यते बुध्यते खिद्यते बुध्यते न आत्मनेपदीरूपम् अस्तु आम् आत्मनेपदीरूपम् अस्तु दशमगणस्य दशमगणे आय इति प्रत्ययः सो नाट् जस्ट् य आम् अस्तु वा अत्र धातुपाठे आकारान्तदातवः भवति अत्र किञ्चित् भिन्नः फार्मुला भवति आकारान्तदातवः इत्युक्ते दा ज्ञा स्था या भा ये सर्वे अस्ति चेत् तत्र किं भवति अत्र पकारः आगमः पकारस्य आगमः भवति कुत्र भवति पकारस्य आगमः निच् प्रत्ययात् पूर्वं निच् प्रत्ययात् पूर्वं पकारस्य आगमः भवति अत्र यदा आकारान्तदातवः सन्ति चेत् तस्य धातुः एव स्वीकुर्वन्तु तेषां धातवः एव स्वीकुर्वन्तु सरलः भवति अतः अहं वदामि पूर्वं वयं किं कृतवन्तः पठति पाठयति हसति हासयति लट् रूपं कृतवन्तः किन्तु अत्र आकारान्तदातवः अस्ति चेत् धातवः एव स्वीकुर्वन्तु अत्र धातवः दा इति धातुः अस्ति
निच् प्रत्ययः इ अस्ति तस्मात् पूर्वं पकारस्य आगमः भवति अतः दापि निजन्तधातुरूपं दापि अत्र इ स्थाने अयः आदेशः भवति तिङ् प्रत्ययः 3 योजनीयम् अतः दा इप् इ स्थाने निच् प्रत्ययस्थाने अय आदेशः भवति तदनन्तरं तिङ् प्रत्ययः ति भवति अतः रूपं दापयति Is this da in dane dana karanartham? ददाति That is a fourth juhotyadi. जुहोत्यादि तृतीयगणः सो अत्र ददाति इत्युक्ते तस्य निजन्तरूपं किं दापयति किन्तु वयं धातु स्वीकृत्य एतादृशं कुर्वन्ति चेत् सरलः भवति तादृशं न्या किं भवति न्यापयति न्यापि इति धातुः यथा दापि तादृशं न्यापि इति भवति न्या योगः पकारः योगः निच् प्रत्ययः इ निजन्तधातुरूपं न्यापि न्यापयति तादृशं बापयति बापयति इत्युक्ते टु मेक् सम्थिङ्ग् शैन् स्थापयति लट् लकाररूपं किं भवति स्था धातु तिष्ठति तिष्ठति किन्तु तस्य निजन्तरूपं स्थापयति स्थापि इति निजन्तधातुः भवति स्थापयति This bapayati is like a bhaskaraha. It is satyam yapayati to make somebody go ya ityukte gacchati iti arthah yapayati ityukte yati ityukte gacchati yapayati ityukte to make somebody go स्नापयति स्ना इत्युक्ते टेकिंग बात् स्नापयति इत्युक्ते मेकिंग somebody to take bath ग्रापयति इत्युक्ते make somebody to smell okay so आकारान्त धातवः ये सर्वे अपि एतादृशं भवति पकारस्य आगमः भवति मध्ये किमपि गणः ददातु राइट किमपि गणः आम् अतः ज्ञापयति स्थापयति स्नापयति सर्वे स्मरन्तु यजन्तानां धातूनाम् अपि आकारादेशः भवति एकारः ऐकारः ओकारः औकारः ते अपि आकारः इत्येव भवति उदाहरणं वे किं भवति वा इति भवति तदनन्तरं तदपि वापयति टु मेक् somebody weave वापयति इत्युक्ते तादृशं गै इति धातुः गा इति भवति परिवर्तनं भवति धातौ एव परिवर्तनं भवति गै धातुः गा इति भवति तस्य निजन्तरूपं गापयति गायति लट् लकाररूपं गायति निजन्तरूपं गापयति it goes in a circle yes त्रा इति भवति तस्य निजन्तरूपं त्रापयति to make somebody protect रक्षणार्थी द्या इति भवति अतः द्यापयति अतः to make somebody pray to make somebody meditate द्यापयति to make somebody meditate
अत्र केवलम् अत्र अपवादः सर्वदा भवति एव। अतः पकारस्य स्थाने यकारः आदेशः भवति। पा इति धातौ पिबति, तस्य धातुः पा, तत्र यकारः भवति, पकारः न। अतः पायि इति निजन्तधातुरूपं निजन्तधातुरूपं पाययति इति भवति। लट्लकाररूपं निजन्तलट्। सर्वेषु आकारान्तधातुषु किं भवति? यकारः एव भवति। भापयति, क्षम्यतां, पकारः एव भवति। ज्ञापयति, स्थापयति, स्नापयति। किन्तु पिबति तस्य निजन्तलट्लकाररूपं पाययति, पापयति न, पाययति। स्मरन्तु। किमपि प्रश्नः अस्ति वा? पद पायसं उत्पन्नं could be पायसं। So payati itukte to make somebody drink. So atra vishesha rupa to make somebody what? To make somebody drink. Drink. Okay. शिशुः क्षीरं पिबति, अम्बा शिशुं क्षीरं पाययति. So the Amba is making the baby to drink milk. Okay. अस्तु. अत्र केचन अत्र विशेषरूपाणि सन्ति. शृणोति, श्रावयति. क्रीणाति, क्रापयति. बिभेति, बाययति. करोति, कारयति. जागर्ति, जागरयति. एतेषु पदेषु मूलधातुः जानन्ति चेत् भ्रमः न भवति. पश्यति, तस्य धातुः दृश्, अतः निजन्तरूपं दर्शयति. इच्छति, धातुः इष्, अतः निजन्तरूपं येषयति. तिष्ठति, धातुरूपं स्था, अतः स्थापयति. जिग्रति, तस्य धातुः ग्रा, अतः घ्रापयति. सिञ्चति, तस्य धातुरूपं सिच्, अतः सेचयति. तत्र किञ्चित् स्मरन्तु. अभ्यासं कृत्वा आगच्छति, अतः चिन्ता मास्तु. अभ्यासं कृत्वा कृत्वा वयं ज्ञातुं शक्नुमः. भुङ्क्ते, तस्य धातुरूपं भुज्, भोजयति. गृह्णाति, तस्य धातुरूपं ग्रह्, अतः ग्राहयति. किमपि संशयः अस्ति वा? सेचयति अर्थं किम्? किं? सेचयति. Burn. To make burn. सेचयति इत्युक्ते टु मेक् स्प्रिङ्कल्. सिञ्चति इत्युक्ते स्प्रिङ्क्लिङ्ग्. सेचयति इत्युक्ते टु मेक् स्प्रिङ्कल् द वाटर् or something else. सिञ्चति इत्युक्ते स्प्रिङ्क्लिङ्ग्. अभिषेचनम्. I'm trying to think of अभिषेकम्. अस्तु अस्तु अस्तु. सो सिञ्चति इत्युक्ते स्प्रिङ्क्लिङ्ग्. अभ्यासः कुर्मः वा? हसति किं भवति? हासयति. भवन्तः एव, अहं न आह्वयामि, भवन्तः एव वदति वा प्रत्येकं पदं?
अस्तु रुक्मिणी भगिनी भवती वदति वा हसति हासयति हा हर्षा भगिनी तरति तारयति राजश्री भगिनी संहरति हारयति संहारयति भवान् वदति वा प्रशान्त प्रशान्त अस्तु महोदय क्षम्यतां भवती भवती भावयति सम्यक् रोहिणी भगिनी स्मरति स्मारयति स्मारयति सर्वे अहं पृष्टवती वा कोऽपि अत्र ओ अस्तु महोदय भवती भावयति तत्र उत्तमपुरुष एकवचनरूपम् इदं भावयामि भावयेत् आत्मनेपदरूपं किल भावयति इस् दट् फ्रॉम दिस वन भावयामि भूधातुः परन्तु that also okay oh never mind I was looking at the ayah and then I got confused okay अस्तु मधुमती भगिनी नयति so no don't look the actual dhatu भ्रमः भवति इदानीं केवलं किं कुर्वन्तु नकारः आ इति भवति ति पूर्वं यकारं योजनीयम् नेयति आ इति भवति अतः न किं भवति नायति is it नाययति अत्र यकारः क्रियापदे एव अस्ति अतः यकारः द्वयं नयति नाययति so you don't have to look at the dhatu which is nayati the basic form is ni isn't it basic form is needed but what I would suggest is first get familiarized with the rupas then we can learn how it is getting derived because if I start what I meant to say was ni is the form of nayati right so I thought e is there so I thought it will be different okay so because in the exam you will be given only lat lakara rupas from that you have to figure out what is the nijanta rupa so this will be the fastest method so I am suggesting this but we will learn how from ni dhatu nayi iti nijanta dhatu katam bhavati iti we will learn it sometime later first let us get familiarized with the rupani forms okay so Mahodaya all the Dashama Gana dhatus will have double ya is it like I don't know other examples like Nayati is become Nayayati will they all have so all the Dashamagana dhatus will have yakara already so will it become double then Nayayati and then I don't know other examples will it become like that Nayati Dashamagana dhatu I don't know Bhadigana ni is not Dashamagana dhatu ni is Bhadigana dhatu अत्र अय श्रूयते but it's not because of the Dashamagana dhatu it's not Dashamagana ni dhatu ni dhatu so then no if suppose already the dhatu has yakara will it become then double like that like yeah nrityati means nrityati nartayati iti bhavati
ar, r will become ar, so nartayati. But there it doesn't become double. Yeah. Samyak. Satyam. महोदय भवती उक्तवती दशमगणे अय द्विवारं न भवति भवती उक्तवती आम् सत्यम् अत्र सर्वदा निच् प्रत्ययः एकमेव भवति स्वार्थे निच् नो चेत् प्रेरणार्थे निच् महोदय एकः संशयः न भवती भूधातोः उत्तमपुरुष एकवचनम् इस् भवामि not so bhavayati is I thought bhavayami raghuramam iti so tatra is this the same bhavati or is the same thing or is no different? I think it is bhavat sapta no bhavat rupan which shabda I'm sorry na shruyate bhavat no bhavat no bhavayami raghuramam yeah ekah see even bhavaye ityapi rupam shrunvati that be that swarte meaning which no bhavayami means praying the god give me prerna to do that like that bhavayami swarte is it swarte meaning अहम् एकवारं दृष्ट्वा एव वदामि अस्तु महोदय एकवारम् अहं दृष्ट्वा वदामि अस्तु महोदय आत्मनेपदिनः that becomes परस्मैपति रूपं लिजन्त रूपं so सर्वदा that happens तस्मिन् विषये अपि अग्रिम स्लैड् मध्ये अस्ति अभ्यासं कृत्वा चर्चां कुर्मः तस्मिन् विषये क्षम्यतां चिन्ता मास्तु अतः नयति नाययति गच्छति Mahodaya I have a clarification Mahodaya can I have a clarification on this nayati only Nayati, the dhatu is ni. So Satyam. then if it is ni, we then you've said we have to just add ya if it is e. If it is a, e or u, then we have to just add. So if it is ni dhatu, then is it niyati and not nayayati? How does that rule doesn't apply here? No. Let's not get into the derivation from the dhatu now. What I'm suggesting is, please look at the kriya padam and the first letter, please make it vriddhihi. If it is a, make it as a, and if it is e, make it a. Gunaha. Vu means o, r means ar. Only the first letter of the kriya padam. Okay. Now let's not get into the yati. derivation. Okay. Yeah, because if I start saying it now, it will be a total confusion. So first let us get familiarized with the verb forms, kriya padani. Okay. Once you got confidence about the kriya padani, abhyasam kritva, then we can go for the derivation part. It is simple only. But आदवेव अहं वदामि चेत् भ्रमः भवति एव. अतः पूर्वं क्रियापदानि रूपाणि किम् इति वयं सर्वे ज्ञात्वा तदनन्तरं कथं भवति इति विषये अपि वयं द्रक्ष्यामः. धन्यवादः. सो गच्छति किञ्चित् भिन्नरूपं भवति. गमयति. गमयति. सम्यक्. लिखति. रुक्कु भगिनी वदति वा? लेखयति. हर्षा भगिनी?
कंपयति। सम्यक्। राजश्री भगिनी। वन्दते वन्दयते वा वन्दयति। सर्वे अपि अयति अयति इत्येव भवति। वन्दयति वन्दयति। अतः क्रियापदम् आत्मनेपदरूपं वा परस्मैपदरूपं वा किमपि भवेत्, तत्र निजन्तरूपं परस्मैपदीरूपम्। अतः वन्दयति। प्रशान्त महोदय। बुध्यति बुध्यति न बु अस्ति किल, बोधयति बोधयति बोधयति। रोहिणी भगिनी। स्पृशति स्पर्शयति। सम्यक्। मधुमती भगिनी। रोहति। उपसर्ग त्यजतु। रोहति किं भवति? Maybe she is not there. Oh, astu. Muted. She is muted. Maybe she's. I'm not. here. I'm sorry. I'm here. You're muted. Yeah, I was muted. Yes. Actually, with the answer also, I'm muted. I'm thinking only. Arohati. Aro. I mean, O becomes A. No. So. See, gunaha is happened only for 3 letters. Okay. E, U, R. This is Ajanta letter, right? Ro. O. अतः किमपि परिवर्तनं न भवति, केवलं यकारः योजनीयं ति पूर्वम्। अतः किं भवति? आरोहयति। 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 Mahoday, is this ruh dhatuh? Please don't go for the dhatu. Okay. I'm saying it again and again because I'm teaching it entirely. No. You should know it. But what I'm saying is I'm teaching it entirely from the point of view of the exam. In the exam, they are not going to give you dhatu there. They are going to give you only the latlakara rupam and going to say change it to nijanta rupam. So I'm teaching here like from anijanta latlakara rupam, we will get the nijanta latlakara rupam. But you have to know how it is getting changed. But for now, let's practice the forms. Then later, I will explain how it is getting, how we get the form, dhatu form. Okay? Dhanyavad. So, bhungte. All these results are like Prathama Purusha Ekavachana Rupani. Yes. Okay? Like the regular latlakara rupam, these also comes in all the lakaras. I'm going to say all those things in the next slide. But for now, let's practice the forms. Let's get acquainted with the forms. Okay? So, bhuj, bhungte, dhatuh bhuj. So, vishesha dhatuh, kim bhavati? Bhojayati. अस्तु। हर्ष महोदय। पश्यति दर्श धातु, सो दर्शयति। दृश् धातुः, अतः दर्शयति। राजश्री महोदय। क्रीणाति, विशेष धातुरूपम्। न विशेष धातु, अतः क्रापयति। क्रीणाति क्रापयति।
क्रीणाति क्रापयति। प्रशांत महोदय। महोदय नृत्यति। ऋ अस्ति, ऋ स्थाने किं भवति? अर् नर् नर् नर्पयति। नर्तयति, सम्यक्। रोहिणी भगिनी। कुप्यति कोपयति। सम्यक्, कोपयति। मधुमती भगिनी, एतदपि विशेषरूपं। बिभेति। बिभेति। The rupam will be entirely different. Some payati will come, is it? Bhayayati. Okay. Bibeti. Bhayayati. Bhayayati. So please remember, for Krinati it is Krapayati. Tadrisham Bibheti, it is Bhayayati. If it is Bhunkte, Bojayati. For Pashyati, you know, Darshayati. Okay. So these are all special forms. So you have to just remember it, memorize it. Padatuhu api. Payayati. Payayati. Yeah. Tishtati. Kasyaha avasaraha. Rukmini Bhagini. Sthapayati. Sthapayati. Harsha Bhagini. Ramate. Ramate. Ramayati. Ramayati. Rajshri Bhagini. Atati. Atayati. Samyak. Atayati. Prashant Mahodaya. Shamyatam. Kimartam iti aham na janami. Astu. Abhyasah vakyam. Atra. सेविका कार्यं करोति, स्वामिनी सेविकया कार्यं करोति, यति करोयति, no, कुर्व्यति. Karoti is always a different rupam only. So karoti karayati. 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 Karoti karayati. Karayati. Rohini Bhagini. पुस्तकं तत्रैव तिष्ठति. अंशः पुस्तकं तत्रैव स्थापयति. सम्यक्. मधुमती भगिनी. उमेशः पुस्तकं ददाति. अम्बा पुस्तकं. Now here you have to focus on the dhatu. If you know the dhatu, it is easy for. Dadati. Da, so it is da dhatu. आकारान्त धातवः सन्ति चेत् अत्र कस्य वर्णस्य आगमः भवति? पकारः. सम्यक्. So दापयति. सम्यक्. दापयति. रुकु महोदय. रुकु महोदय. पतति. पातयति. सो वानरः वृक्षात् फलं पातयति. हर्ष महोदय.
कोकिलः नीडं गच्छति काकः कोकिलं नीडं गमयति मकार गम धातु राजश्री महोदय पुत्री क्षीरं पिबति पितामही पुत्री क्षीरं पाययति अत्र पुत्रीम् एव किन्तु न जानामि अस्तु अत्र पुत्रीं क्षीरं किं भवति सम्यक् पाययति महोदय पञ्चमः वाक्यः अर्थः किं कोकिलः नीडं गच्छति वा kokila the bird it goes to the nest it is going to the nest and this one kakah kokila means what the crow is making the kokila bird to go to the nest oh kakah kokilam needam gamayati so the kokila bird is not going by itself the crow is making it to go to the nest okay प्रशांत महोदय छात्रा गीतं गायन्ति शिक्षिका छात्रान् गीतं आकारान्त धातुः गायायति नो आकारान्तः अस्ति चेत् धातुः यथा धा यथा न्या तादृशं गा इति अस्ति ददाति किं भवति दादातु दापयति इति भवति गा धातु किं भवति पा नो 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 आकारान्तः धातुः अस्ति चेत् पकारस्य आगमः भवति किल गापयति गापयति सो गा धातु अतः गापयति रोहिणी महोदय अध्यापकः योगासनं करोति अध्यापकः योगासनं कारयति पुनः एकवारं करोति अस्ति अत्र अस्तु मधुमती भगिनी छात्रः गद्यं शृणोति शिक्षकं छात्रं गद्यं श्रावयति सम्यक् श्रावयति शृणोति श्रावयति अस्तु रुकु भगिनी वृद्धः उपविशति युवकः वृद्धम् उपवेशयति सम्यक् उपवेशयति स्पष्टं वा किमपि संशयः अस्ति वा so महोदय यत्र for example ninth one शिक्षकः छात्रं गद्यं श्रावयति those will be श्रावयति then become द्विकर्मकः वा there are two karmas आम् सत्यम् अत्र we'll be learning about that in the next class कुत्र द्वितीया विभक्ति भवति कुत्र तृतीया विभक्ति भवति इति सो निजन्त पदव्यवस्था सो निजन्ताः शब्दाः धातवः भवन्ति अतः सर्वेषु लकारेषु रूपाणि भवन्ति यथा लट् लकार धातुपाठे पट् धातु काद् धातु तस्य लकाररूपाणि सन्ति तेषां लकाररूपाणि सन्ति तादृशं पाटी कादि तेषामपि सर्वेषु लकारेषु रूपाणि भवन्ति निजन्ताः प्रायः उभयपदिनः
mostly all the nijantas are ubhayapadinah. अतः पाठयति पाठयते अपि भवति एव, रूपद्वयं भवति. पाठयति पाठयते, भोजयति भोजयते, कारयति कारयते. किन्तु केषाञ्चन निजन्तानाम् आत्मनेपदरूपाणि न भवन्ति. यथा दृ धातुः धारयति, नश् धातुः नाशयति, कम्प् धातुः कम्पयति, युद् धातुः योदयति. तेषाम् आत्मनेपदरूपाणि न भवन्ति, केवलं परस्मैपदी रूपाणि एव. परन्तु सर्वेभ्यः निजन्तेभ्यः परस्मैपदम् अवश्यं भवति. अतः सर्वेषामपि धातूनां निजन्तत्वेन प्रयोगे परस्मैपदयुक्तानां रूपाणां प्रयोगेन दोषः न भवति. अतः सर्वेषु धातुषु निश्चयेन परस्मैपदीरूपं भवति, किन्तु आत्मनेपदीरूपं निश्चयेन न वक्तुं शक्नुमः. अत्र यथा दृ धातु, नश् धातु, कम्प्, युद् तेषां केवलं परस्मैपदीरूपमेव भवति, आत्मनेपदीरूपं नास्ति. अतः सर्वदा परस्मैपदीरूपमेव वयं प्रयोक्तं कुर्मः चेत् दोषः न भवति. दोषरहितं वाक्यं वक्तुम् इच्छन्ति चेत् परस्मैपदीरूपमेव स्वीकुर्मः. ओके, निजन्तरूपे परस्मैपदीरूपं स्वीकुर्मः चेत् दोषः न भवति. We generally use only parasmaipadi rupam for nijanta. We don't use the atmanepadi rupam. Atah parasmaipadi rupam svikurmah chet nischayena doshah na bhavati. Sarveshu dhatushu parasmaipadi rupam bhavati eva. किमपि संशयः अस्ति वा? न महोदय. समयः अस्ति वा? 5 निमिषमेव. निजन्तलकाररूपाणि. सो अत्र निजन्तलकाररूपाणि सन्ति. वयं केवलं लट् रूपं दृष्टवन्तः. लट् रूपाणि जानन्ति चेत् अन्य लकाराणां रूपाणि ऊहनं कर्तुं शक्नुमः. लट् लकाररूपम् इत्युक्ते निजन्तलट्लकाररूपमेव. उदाहरणं पश्यामः. अत्र अनिजन्तरूपं पठति, निजन्तलट्रूपं पाठयति. सो इफ् यु नो पाठयति जानन्ति चेत् अन्य लकाररूपम् ऊहं कर्तुं शक्नुमः. यथा अत्र लट् लकाररूपं पाठयति, तस्य लिट् लकाररूपं पाठयिष्यति. अत्र इष् योजनीयं. कुत्र योजनीयं? यति पूर्वं इष् योजनीयं. सो पाठयिष्यति, पाठयिष्यति. अत्र लङ् रूपे वयं सर्वे जानीमः अकार भवति, आदौ अकारः भवति सर्वेषु लङ् लकाररूपे. अतः अ भवति. पाठयति ति स्थाने इत्, पाठयत्. अतः अपाठयत्. निजन्तरूपं लङ् लकाररूपम् अपाठयत्. किन्तु उपसर्गः अस्ति चेत् लङ् लकाररूपे किञ्चित् अवधेयं दातव्यम्. उदाहरणं प्रवेशयति इति अस्ति. अत्र प्र उपसर्गः, वेशयति इत्यस्य लङ् लकाररूपम् अवेश्यत्. सो प्रयोगः अवेश्यत्, प्रावेश्यत्, प्रावेशयत् इति भवति. प्रा इति भवति, प्रा इति भवति लङ् लकारे. निवेदयति, अत्रापि नियोगः अवेदयत्, न्यवेदयत्. यन् सन्धि भवति, सन्धिकारणेन न्यवेदयत्. अतः उपसर्गः अस्ति चेत् किञ्चित् अवधेयं दातव्यं, सन्धिकार्यं भवति इति कारणेन. अत्र लोट् पाठयति, ति स्थाने तु, अतः पाठयतु. ओके, सो पाठयति तस्य लृट् लकाररूपं पाठयिष्यति,
इष् मध्ये आगच्छति यति पूर्वम् इष् लङ्लकाररूपम् आदौ अकारः भवति अन्तिमवर्णः ति इत् इति भवति अतः अपाठयत् तस्य लोट् लकाररूपं पाठयति पाठयतु पठति पठतु किल तादृशं पाठयति पाठयतु स्पष्टं वा किमपि संशयः अस्ति वा अत्र रूपाणि सन्ति सर्वे पश्यन्तु गृहे पश्यन्तु सर्वे स्लैड् मध्ये अस्ति अभ्यासम् एकवारं कुर्मः वा प्रयत्नं करोति वा कुर्वन्ति वा पठति इत्यस्य लट् लकाररूपं किं भवति आदौ लट् लकाररूपं वदतु निजन्त लट् लकाररूपं जानन्ति चेत् अन्यलकाररूपं सरलं भवति अतः पाठयति लट् लकाररूपं पाठिष्यति. Did you say lit? Did you say lit or la? What like lit? No. Lit. भविष्यकालरूपं. पाठिष्यति. पाठयिष्यति. पाठयिष्यति. इष् योजनीयं. मध्ये यति पूर्वम् इष् योजनीयं. पाठयिष्यति. लङ्लकाररूपं पाठयति इति अस्ति तस्य लङ्लकाररूपम् अपाठयत् अपाठयत् लोट् पाठयतु पाठयतु अटति हर्षं रुकुमहोदय भवती करोति वा अस्तु महोदय अटति आटयति आटयिष्यति आटयत् आटयतु सम्यक् हर्ष महोदय भ्रमति भ्रमयति भ्रमिष्यति भ्रमयिष्यति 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 अभ्रमयत् भ्रमयतु लङ् लकाररूपम् अभ्रमयत् अभ्रमयत् भ्रमयतु भ्रमयतु सम्यक् राजश्री महोदय जानाति न्या धातुः ज्ञापयति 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 ज्ञापयिष्यति सम्यक् लङ् अज्ञापयत् सम्यक् ज्ञापयतु सम्यक् प्रशान्त् महोदय आं महोदय गच्छति गम्यति गमयति गमिष्यति गमिष्यति no you have to add yes गमयिष्यति गमयिष्यति then अगमयत् सम्यक् and then अगमयतु गमयतु sorry गमयतु सम्यक् रोहिणी भगिनी तिष्ठति स्थापयति स्थापयिष्यति अस्थापयत् and then स्थापयतु सम्यक् मधुमती भगिनी
उद्यते बोधयति सम्यक् बोधयिष्यति अबोधयत् बोधयतु सम्यक् रुकु महोदय ददाति दापयति ददाति दापयति दापयति दापयिष्यति अदापयत् दापयतु सम्यक् श्रीभारती मम नाम शारदा महोदय। ओ अस्तु महोदय पूर्वं न दृष्टवती क्षम्यताम् अहमपि लेखनं करोमि प्रयत्नं अस्तु महोदय क्षिपति क्षिपति क्षेपयति सम्यक् क्षेपयति क्षेपयतु अक्षेपयत् अक्षेपयत् भविष्यत्कालरूपं क्षेपयिष्यति क्षेपयिष्यति अक्षेपयत् क्षेपयतु सत्यम् उत्तमम् रुकु महोदय रुकु महोदय अस्ति वा शृणोति श्रावयति श्रावयिष्यति अश्रावयत् श्रावयतु सम्यक् हर्ष महोदय अस्तु नूतनविषयम् अस्तु अग्रिमवर्गे पठिष्यामः 9 o'clock महोदय एकः भ्रमयति is it भ्रमति भ्रमयति you said भ्रामयति न भवति भ्रामयति भ्रामयति न भवति okay भ्रामयति दोषः भवति okay and then भ्रामयत् then no abhramayat okay abhramayat okay and then one more see bhavayati is the latlakara prathama purusha ekavachanam so bhavayami is uttama purusha ekavachanam samyak satyam okay so you can see the forms in Ashtadhyayi website so you all know right एकनिमिषम् अहं दर्शयिष्यामि समयः अस्ति वा अस्तु एकनिमिषम् समयः जातः कोऽपि गन्तुम् इच्छन्ति चेत् कृपया गच्छन्तु नो चेत् तिष्ठन्तु धन्यवादः अस्तु भगिनि धन्यवादः शेर् करोमि धन्यवादः महोदय अस्तु भगिनि so in Ashtadhyayi website if you go and see you can type any dhatu okay for example kup dhatu asti atra kupyati tasya nijanta rupam atra gatva pashyanti chet tasya kopi iti nijanta dhatuh atideshika dhatuh तत्र पश्यन्तु सर्वेषु लकारेषु सन्ति कोपयति कोपयतः कोपयन्ति कोपयसि so धातुपाठे धातवः रूपाणि भवन्ति किल तादृशं निजन्तधातुरूपाणि अपि भवन्ति एव तत्र कोपयिष्यति तादृशं लुट्लकाररूपं लोट्लकाररूपं कोपयतु एतादृशम् अस्ति अत्र
अतः किमपि संशयः अस्ति चेत् तत्रापि गत्वा पश्यन्तु। अस्तु, कोऽपि श्लोकं वदति वा? प्रार्थनाश्लोकं, मङ्गलश्लोकम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। नमो गुरुभ्यो नमः। हरि ओम। हरि ओम। धन्यवाद। धन्यवादः महोदय। धन्यवादः।